अहसूते सव्यं तव नयनमर्कात्मकतया त्रिया मां वामन्ते सृजति रजनीनायकतया तृतीया ते दृष्टिः दरदलितहेमाम्बुजरुचिः समाधत्ते सन्ध्यां दिवसनिशयोरन्तरचरीम् अहसूते सव्यं तव नयन मर्कात्मकतया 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 प्रिया मां वामन्ते सृजति रजनी नायकतया प्रिया मां वामन्ते सृजति रजनीनायकतया प्रिया मां वामन्ते सृजति रजनीनायकतया प्रिया मां वामन्ते सृजति रजनीनायकतया तृतीया ते दृष्टिः दरदलित हेमाम्बुज रुचिः तृतीया ते दृष्टिः दरदलितहेमाम्बुजरुचिः तृतीया ते दृष्टिः दरदलितहेमाम्बुजरुचिः तृतीया ते दृष्टिः दरदलितहेमाम्बुजरुचिः समाधत्ते सन्ध्या दिवसनिशयो रन्तरचरीम् समाधत्ते सन्ध्या दिवसनिशयोरन्तरचरीं समाधत्ते सन्ध्यां दिवसनिशयोरन्तरचरीं समाधत्ते सन्ध्यां दिवसनिशयोरन्तरचरीम् अहसूते सव्यं तव नयनमर्कात्मकतया प्रिया मां वामन्ते सृजति रजनीनायकतया तृतीया ते दृष्टिः दरदलितहेमाम्बुजरुचिः समाधत्ते सन्ध्यां दिवसनिशयोरन्तरचरीम्